जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। चतुर्दशोऽध्यायः गुणत्रयविभागयोगः। त्रयोदशतमः श्लोकः। अप्रकाशः अप्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। ओम। गीताचार्यः श्रीकृष्ण परमात्मा अर्जुन समेतम् अस्मान् सर्वान् गुणत्रयविभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, यदा आलस्यम् अप्रवृत्तिः प्रमादः मोहम् एते वर्धयन्ति तदा द्विगुण अपेक्षया तमोगुणस्य प्राधान्यं दृश्यते। यदा नियमितकर्माणि कर्तुम् अनिच्छुता अनुभवसि, यदा त्वाम् आलस्यं श्रामयति, यदा त्वम् अनुचितकर्माणि कर्तुम् इच्छसि, तथा यदा अज्ञानेन तव प्रसमीक्षा आवृता भवति, तदा त्वयि तमोगुणप्राधान्यस्य प्रभावः अस्ति इति त्वम् अवगच्छ अर्जुन। एवं श्रीकृष्णपरमात्मा अत्र अस्मान् उपदिशति यत् गुणत्रयः सत्त्वगुणः, रजोगुणः तथा तमोगुणः अस्माभिः सदैव वर्तन्ते, तथा भिन्नसमयेषु उत अवस्थासु एकः गुणः अन्ययोः गुणयोः आधिपत्यं करोति। तदनुसृत्य अस्माकं कर्माणि अपि भवन्ति इति। अतः अस्माकं कर्मसु आलस्यं वर्जयन्तः, अनुचितकर्माणि न कुर्वन्तः, सात्विक आहारान् स्वीकुर्वन्तः वयं सर्वे सत्त्वगुणं वर्धयितुम् आत्मज्ञानं प्राप्तुं च प्रयत्नं कुर्मः। एवं वयं सत्त्वगुणं वर्धयितुं रजोगुण तथा तमोगुणं न्यूनीकर्तुं प्रयत्नं कुर्वन्तः त्रिगुणानां प्रभावात् मुक्ताः भवितुं प्रयत्नं कुर्मः। श्रीकृष्णपरमात्मनः उपदेशान् ध्यायन्तः श्रीमन्नारायणप्राप्तिः एव जीवलक्ष्यम् इति मत्वा तदर्थं शरीरस्य सदुपयोगं कुर्वन्तः, श्रीमन्नारायणे शरणागतिं कुर्वन्तः श्रीकृष्णपरमात्मनः वचनानि अनुसरामः। अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत् करिष्ये वचनं तव इत्युक्ते, हे कृष्ण, भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् 8 विषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया
अन्यपूजा तपः यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। अप्रकाशः अप्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन। ॐ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन।